यदा यदा धर्म से ला भारत अभ्युत्थानम् अधर्मस्य तदात्मानम् सृजाम्यहम् परित्राणाय साधूना विनाशाय च धर्म संस्थापनाथाय संभवामि युगे युगे जय श्रीकृष्ण वसुदेवसुतन् देवं कंसचाडूरमर्दनम् देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुम् कृष्णौ वन्दे जगद्गुरुम् ॐ श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अथैकादशोऽध्यायः अर्जुन उवाच मदनुग्रहाय परमंगुह्य मध्यात्म संजितम् यत्वयोक्तं वचस्ते न मोहो यं विगतो मम पवाप्ययौ भूतानां श्रुतौ विस्तरशो मया त्वत्तख कमलपत्राक्षमाहात्म्यमपि चाव्ययम् एवमेतद्यथाथ त्वमात्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपमैश्वरं पुरुषोत्तम मन्यसे यदि तत्सक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे दर्शयात्मानमव्ययम् श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोथसहस्रसः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान्वसूनुरुद्रानश्विनौ मरुतस्तथा बहुन्यदृष्टपूर्वाणि पश्याश्चर्याणि भारत इहैकस्तञ्जगत् कृत्स्नं पश्याद्य सचराचरं मम देहे गुणाकेशयच्चान्यद् द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुमनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः मे योगमैश्वरम् सञ्जय उवाच एवमुक्त्वा ततो राजन्महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमहेश्वरम् अनेकवक्त्रनयनमनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोद्यतायुधम् दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवमनन्त सूर्यसहस्रश्च भवेद् युगपदुत्थिता यदि भासदृशी सा स्याद्भासस्तस्य महात्मनः तत्रैकस्थं प्रविभक्तमनेकधा अपश्य देवदेवस्य शरीरे पाण्डवस्तदा तत्ततः स विस्मयाविष्टोरिष्टरो माधनञ्जयः प्रणम्य शिरसा देवं कृताञ्जरीरभाषत अर्जुन उवाच पश्यामि देवांस्तव देवदेः सर्वांस्तथा भूतविशेषसङ्घान् ब्रह्माणमीशं कमलासनस्तमृषींश्च सर्वानुरगांश्च दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तन्नमध्यन्नपुनस्तवादिं पश्यामि विश्वेश्वरविश्वरूप इरीटिनं पश्यामि विश्वेश्वरविश्वरूप च ते जोराशिं सर्वतो दीप्तिमन्तम्

अनादिमध्यान्तमनन्तवीर्यमनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्त स्वतेजसा विश्वमिदन्तपन्तम् द्यावापृथिव्योरिदमन्तरं हि व्याप्तन्तो यैकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपमुग्रन्तभेदल्लोकत्रयं प्रव्यथितं महात्मन् अमीः त्वां सुरसङ्घा विशन्ति केचिद्भीता प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्घा स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः

बहुधरं बहुदंष्ट्राकरालं दृष्ट्वा लोका प्रव्यथितास्तथाहम् नभस्पृशन्दीप्तमनेकवर्णौ व्यात्ताननन्दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं विन्दामि समं विष्णो ष्ट्राकरालानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जाने न लभे च सर्वप्रसीद देवीश जगन्निवास अमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवा भीष्मोद्रोणः सूतपुत्रस्तथासौ सहास्मदीयैरपि योधमुख्यैः वक्त्राणि ते त्वरमाणाविशन्ति दंष्टाकरालानि भयानकानि केचिद्द्विलग्नादशनान्तरेषु सदृश्यन्ते चूडितैरुत्तमाङ्गैः यथा नदीनां बहवोम्बुवेगास्समुद्रमेवा विमुखा द्रवन्ति तथा विशन्ति वक्त्राण्यभिविज्वलन्ति यथा प्रदीप्तञ्ज्वलन्तं पतङ्गा विशन्ति नाशाय समृद्धवेगाः तथैव नाशायभिषन्ति लोकास्तवापि वक्त्राणि समृद्धवेगाः लीलिहसेग्रसमानः समन्ताल्लोकान् समग्रान् वदनैर्ज्वलद्भिः जो ते जोभिरापूर्य जगत्समग्रम्भासस्तोग्राः प्रतपन्ति विष्णो

वृत्वा भविष्य सर्वे स्थित प्रत्यनी तस्मातिष यशोलभस्व्वा शत्रु भुंस्वराज्यम समृद्ध मय वैते निहता पूर्व निमित्तमात्र सभ्यसाचि द्रोणञ्च भीष्मञ्च जयद्रथञ्च कर्णं तथान्यानपि योधवीरान् मया हतां सञ्जयिमाव्यतिष्ठायुध्य स्वजेता शिरणे सपत्नान् सञ्जय उवाच एतत्श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानक किरीटी नमस्कृत्वा भूय कृष्णं सगदगतं भीतभीत अर्जुन उवाच

कस्माच न मेरन महात्मन गरीयसे ब्राह्मणोप्यादि करित्रे अनंत देवे सजगन्निवासत्वमक्षरम सदसत्तत्परहियत तोमादि देव पुरुष विश्वस्य परनिधानम् वेत्तासिभेदं च परञ्चथामत्वया ततं विश्वमनन्तरूप वायुर्यमोऽग्निर्वरुणः सशाङ्ख प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेस्तु सहस्रकृत्व पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादथ पृष्ठतस्ते नमोस्तुते सर्वतएव सर्व अनंत वीर्यामित बिक्रमस्तम सर्वम समाप्नुषिततोषि सर्वः सखेति मत्वा प्रसहयदुत्तम हे कृष्ण हे यादव हे सखेति अजानतामहिमानन्तभेदं मया प्रमादात् प्रणयेन वापि यच्चावहासार्थमसत्कृतोऽसि विहारशय्यासन भोजनेषु एकोऽथवाप्यच्युत तत्समक्षं त्वामहमप्रमेयम् पितासि लोकस्य चराचरस्य त्वमस्य पूज्यस्य गुरुर्गरीयान् न त्वसमुस्त्यभति कः कुतोन्यो लोकत्रयेप्यप्रतिमप्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादयित्वामहमीशमीड्यम् पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियार्या हसि देव सोढुम् अदृष्टपूर्वं ऋषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवे स जगन्निवास किरीटिनं गदिनञ्चक्रहस्तमिच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भवविश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुने दम्रु रूपं परं दर्शितमात्मयोगात् ते जोमयो विश्वमनन्तमाध्ययन्मे त्वदन्येन न दृष्टपूर्वम् न एवं रूपशक्य अहं नृलोके द्रष्टुं तु धन्येन कुरु प्रवीर माते व्यथामा च विमूढभावो दृष्ट्वा रूपं घोरमीदृङ्ममेधं व्यपेतभिप्रीतमनाः पुनस्पं तदेवमैभिष्ट तदे मे रूपमीदं प्रश्य सवाच इतर्जुनौवा सुदेवस्तथोशोकूप रुप, दर्शयास भूय आश्वासयास चीतमेनम भूवा पुनः सौम्य अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव जनार्दन इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः श्रीभगवानुवाच सुदूर्दर्शमिदं रूपं दृष्टवानसि नसि ते वा रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदैर्न तपसा न दानेन न चेज्यया शक्य एवंविधो द्रष्टुं दृष्ट्वा मां यथा भक्त्या त्वनन्यया शक्य अहमेवं विधोऽर्जुन ज्ञा तुन्द्रष्टुञ्च तत्त्वेन प्रवेष्टुञ्च परन्तप मत कर्म कृण मत परमो मद भक्त संगवर्जितः सर्वभूतेषु यस्मामेति पण्डव ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सुब्रह्मस्त्रे श्रीकृष्ण संवाद दर्शन योगो नाम ओम श्री कृष्णार्पणमस्तु योगी संस चिदानन्दं वासुदेवं व्रजप्रियं धर्मसंस्थापकं वीरं कृष्णौ वन्दे जगद्गुरुं कृष्णौ वन्दे जगद्गुरुं जय श्रीकृष्ण श्रीगुरुचरण सरोज रज मुकुरु सुधारी वरणौ रघुवर जसु जोदाय तनु जानिके सुमिरौ पवन कुमार बलबुधि विद्यादेहुमुहि कलेस सविकार जय हनुमान ज्ञान सागर जय कपि सती मुलोकौजागर रामदूत अतुलित बल धामा अजनि पुत्र पवन नामा महावीर विक्रम बजरंगी कुमति निवार सुमति के संगी कंचन भरन विराज सुबेसा कानन कुंडल कुंचित केसा हाथ वज्र औ ध्वजा विराजय कांधे मूज जने ऊसा जय सुवन केसरी नन्दन तेज प्रताप महाजगवन्दन विद्यावान कुनीयति चातुर राम काज करिवे को आतुर प्रभुचरित्र सुनिवे को रसिया राम लखन सीतामनवसिया सूक्ष्मरूप धरि सियति दिखावा रूप धरि लङ्क जरावा रूप धरि असुर संहारे रामचंद्र के काज संवारे लाय सजीवन लखन जियाए श्री रघुबीर हर शूर लाए रघु रख... बहुत बड़ाई तुम मम प्रिय भरत सम भाई सहस बदन तुम रोजस गावे अस कही श्रीपति कंठ लगावे सन का ब्रह्मादि मुनि सा नारद सारद सहित अहिसा जम कुबेर दिक्पाल जहाँ ते कवि को विद कहाँ ते तुम उपकार सुग्री बही की ना राम मिलाय राजपद दीना तुम्हारो मंत्र विभीषण माना है सब जग जाना जुग सहस्र जो जन पर भानु ली ही मधुर फल जानू प्रभु मुद्रिका मेली माही जल दिरांग गए अचरज नाही दुर्गम काज जगत के जेते सुगम अनुग्रह तुम्हारे देते राम दुआरे तुम वो हो आज्ञा बिनु पैसा रे सब सुखला है तुम्हारी सरना तुम रक्षक काहू को आपन तेज आपै आपीनो लोक हाकते कांपे भूत पिशाच निकट नहीं आवे महावीर जब नाम सुना सब पीरा जपत निरंतर हनुमत वीरा संकट ते हनुमान छुड़ावे मन क्रम वचन ध्यान जो लावे सब पर राम तपस्वी राजा दिन के काज सकल तुम साजा और मनोरथ जो कोई लावे सो जीवन फल पावे चारों जुग पर ताप तुम्हारा है पर सिद्ध जगत उजियारा साधु संत के तुम रखवारे असुर निकंदन राम दुलारे अष्ट सिद्धि नौ निधि के दाता असवर दीन जानकी माता राम रसायन तुम्हारे पासा सदार हो रघुपति के दासा तुम्हारे भजन राम को पावे जनम जनम के दुख विसरा अंतकाल रघुबर पुर जाई जहाँ जन्म हरि भक्त कहाई और देवता चित्तन धरई हनुमत से सर्व सुख करई संकट कटे मिटे सब पीरा जो सुमिरे हनुमत बल बीरा जय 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 हनुमान गोसाई कृपा करहु गुरुदेव की नाई जो सतबार पाठ कर कोई छूट हि जो यह पढ़े हनुमान चलीसा गौरी तुलसीदास सदा की जय नाथ हृदय पवन तनय संकट हरणा रूप राम लखन सीता सहित हृदय वसुसुर भूप सियावर रामचंद्र की जय पवन सुत हनु मान की जय उमापति महादेव की जय